व्याख्या मुद्रां करसरसिजै पुस्तकं शंखचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य चतुर्थपादस्य विचारः चलति। अद्य वयम् अत्वसन्तस्य च धातोः अज्झनगमां सनि छवोः षूडनुनासिके च एतेषां सूत्राणाम् अध्ययनं कुर्मः। तत्र पूर्वं काशिका दृष्ट्या विचारः भवति। अत्र अत्वसन्तश्च धातोः इति सूत्रविषये यद्यपि पूर्वदिनेपि कश्चन विचारः जातः आसीत्, किन्तु अद्य पुनः अपि अस्माभिः किञ्चित् उच्यते। अत्वसन्तस्य अत्र अतु इति अस इति अंशद्वयम्। अतु अस इति शब्दौ अंशौ वा अन्तौ यस्य समुदायस्य तथा भूतः यः धातुः धातुभिन्नः शब्दः सः अत्वन्तः असन्तः भवति। अत्वन्तसन्तस्य च अधातोः अधातु इत्युक्ते धातुभिन्नस्य उभधायाः किं भवति? दीर्घः भवति। किं परे? सम्बुद्धभिन्ने सुप्रत्यये परे इति सूत्रार्थः। यथा अतु प्रत्यान्त विषये अत्र भवत् शब्दः प्रयुज्यते, अत्र डवतु प्रत्यान्तः भवतु शब्दः भवति। एवं अत्र भा धातोः भाति शोभते इति भवान्, अत्र भा धातोः डवत् प्रत्यय कृते सति भवतु इति शब्दः भवति। अत्वन्तः अतु इति डवतु इत्यत्र भवति। एवं क्तवतु प्रत्ययः यः अत्र क्री धातोः क्तवतु प्रत्ययः भवति। करोति इति कृतवान् यः अत्र भूते भवति। तयोरेव प्रत्यक्तखलार्थः अत्र भूते भवति। अत्र भूतकाले एतस्य प्रयोगः जायते कृतवान्। अकरोत् इति कृतवान् या अकार्षीत् इति कृतवान् एवं वक्तव्यं भवति। अकार्षीत् इति कृतवान्। क्री धातु क्तवतु प्रत्ययः। अत्र एतौ भवत शब्दः कृतवत् शब्दश्च एतौ अत्वन्तौ भवतः। एवमेव यथा सुपयः शब्दः सुयशः शब्दः शोभनः शोभनं पयः यस्याः शोभनं यशः यस्य एवं विग्रहे करे सुपयः सुयशः इति भवति। एवं सुस्रोतः शोभनं स्रोतः यस्याः नद्याः। एवं रूपेण अत्र एते शब्दाः सुपयः शब्दः सुयशः शब्दः स्रोतः शब्दः एते सर्वे शब्दाः असन्तः भवन्ति। अत्र समुद्रभिन्ने सुपरे एतेषाम् उपधायाः दीर्घः भवति। अत्र
भवति इति रुद्धः वा घटकः हकारः, कृतवत् इत्यत्र वा घटकः अकारः। एवं गोमत् इत्यत्रापि म घटकः अकारः, यवमत् इत्यत्रापि म घटकः अकारः भवति। अत्र किं जायते पूर्वम्? अत्र भवति शब्दे, कृतवति शब्दे, मतु गोमत् शब्दः, यवमत् शब्दः इति सर्वेपि यथा प्रातिपदिक संज्ञा कृतवतित्वात् कृदन्तत्वात् वा भवति। यथा गोमत् यवमत् इत्यत्र कृदन्तत्वात्, भवत् कृतवत् इत्यत्र कृदन्तत्वात् प्रातिपदिक संज्ञा कृते सुविभक्तत्र नुम् भवति। उक्तिजां श्रवणस्थाने च धातोः इति सूत्रेण नुमागमः। अनुबन्ध लोपे से भवन्त, कृतवन्त, गोमन्त, यवमन्त इति भवति। अत्र किं जायते पूर्वम्? यतोहि अत्र कृते दीर्घे नुमागमः कर्तव्यः इति नियमः। पूर्वं दीर्घः भवति, अतो सन्तश्च धातुः, अनन्तरं नुमागमः भवति। पूर्वं नुमागमः चेत् स्यात् तर्हि अत्वन्तम् अत्र असन्तं वा तत्र भङ्गः स्यात् इति कृत्वा पूर्वं दीर्घे कृते अनन्तरं नुमागमः कर्तव्यः। यदि परत्वात् नित्यत्वात् च पूर्वं नुमागमः क्रियते तर्हि दीर्घस्य निमित्तम् अत्र अतूपथा विहन्येत, असन्तस्य सुयशात् सुपयशात् प्रापि तथैव वक्तव्यम्। अत्र अधातु इति किम्? धातु भिन्नम् अत्र असन्तम् अत्वन्तं च स्वरूपं स्यात् इति विषये उच्यते। यत्र अधातोः इति कथनेन पिण्डं ग्रसते इति पिण्डग्रह पिण्डं ग्रसते इति अत्र क्युप् प्रत्यये कृते पिण्डग्रस इति शब्दः भवति। अत्र ग्रस घटकः यः अस् वर्तते स धातु घटक एव, न तु धातु भिन्नः। अतः अत्र असन्तं मत्वा अत्र दीर्घः न भवति। एवं चर्मं वस्ते इति चर्म वस्, तत्र वस् घटकः यः अस् सः अत्र कीदृशं वर्तते? अत्रापि धातु घटकमेव, धातु भिन्नं नास्ति इति कृत्वा अत्र भवति। चर्मवः, चर्मवत् अत्रापि चर्मवस् इत्यत्रापि चर्मवस्ते इति चर्मवस्। अनर्थकः अपि अशब्दः गृह्यते। अत्र असन्तत्वेन अतत्वेन यद् कश्चन कथयेत् अत्र मतुक् इत्यत्र तवत् इत्ययः वत् भवति सः अर्थवान् वर्तते। एवं सुयशस् सुपयशस् इत्यत्र यः स्वर्ते सः अर्थवान् वर्तते। किन्तु अत्र पिण्डग्रस इत्यत्र यः अस्, चर्मवस् इत्यत्र यः अस् सः अनर्थकः भवति। तर्हि अत्र तु दोषः एव नास्ति, वृत्तिरेव न स्यात्। पुनः कथम् अधातु इति ग्रहणं भवति इति विषयः अत्र आयाति। तद्विषये अत्र उच्यते अनर्थकः अपि अस् शब्दः अत्र गृह्यते। कथमिति? अनेनस्मिन् ग्रहणान्यर्थवता च अनर्थकेन च तदन्तविधिं प्रयोजयन्ति इति परिभाषा वर्तते। अन, इन, अस्, मत्, मन एतेषां यत्र ग्रहणं भवति तत्र अनर्थकस्यापि ग्रहणं भवति, अर्थवतः अपि ग्रहणं भवति, सर्वत्र तदन्तविधिः भवति इति कृत्वा अत्र अनर्थकोऽपि अस् शब्दस्य ग्रहणम् अत्र भवति। अस् शब्दः अतु शब्दस्य भवति इति बोध्यम्। यतोहि अतु शब्दविषये कुत्रापि तथा कथनं न विद्यते, अनर्थकस्यापि ग्रहणं स्यात्। अन्तग्रहणम् उपदेशप्रयोगैकदेशस्यापि अत्यन्तस्य परिग्रहार्थम्। अत्र अन्तग्रहणे यत् कृतं वर्तते सूत्रे अत्यन्तस्य इति अन्तस्य इति उच्यते। अत्र अन्तग्रहणम् उपदेशप्रयोगैकदेशस्यापि अत्यन्तस्य परिग्रहार्थम्। अन्यथा मतुपः ग्रहणं न स्यात्। उपदेशे रूप निर्ग्रह हेतोः नापि न अयम् अत्यन्तः। उपदेशे रूपग्रह हेतौ अत्र आपि अत्र अत्यन्तं न भवति। असम्बुद्धो इत्येव तेन ह्यो गोमन् हे सुपयः अत्र न भवति दीर्घः। एवं अत्र विचारः
काशिका ग्रंथे अत्वन्तस्य च धातुः इति सूत्रविषये भवति। पश्यामस्तावत् भाष्यग्रन्थं। भाष्यकारः अत्र सम्यक्तया किं विचारयति? अत्वन्तस्य दीर्घत्वे पितः उपसंख्यानम्। अत्वन्तस्य ग्रहणे पितः उपसंख्यानं करणीयम्। यथार्थ यः अत्वन्तः भवति असन्तः भवति सः पित् भवेत्। अत्वन्तस्य दीर्घत्वे अत्र पितः उपसंख्यानं कर्तव्यम्। तेन गोमान यवमान, अत्र गो शब्दात् यव शब्दात् अत्र मतु प्रत्ययः, सः पित् वर्तते, तस्य ग्रहणं स्यात्। प्रश्नः भवति किं पुनः कारणं न सिद्ध्येत्? यदा पित् ग्रहणं पितः उपसंख्यानं कर्तव्यम् इति भवान् कथयति, अत्र किं कारणम् अत्र न सिद्ध्येत्? उच्यते अननुबन्धग्रहणे न सानुबन्धस्य ग्रहणं। यत्र अनुबन्धरहितस्य ग्रहणं भवति तत्र सानुबन्धस्य ग्रहणं न भवितुमर्हति। यतोहि अत्र अतु इत्युक्तम्। अतु इति अननुबन्धग्रहणं वर्तते। अत्र मतुभिति मकारानुबन्धः पकारानुबन्धः, सानुबन्धस्य ग्रहणम् अत्र न भवितुमर्हति। अनुबन्धग्रहणे सानुबन्धग्रहणं न इत्येवं पितः न प्राप्नोति, यः पित् वर्तस्य न प्राप्नोति। अत्र अननुबन्धग्रहण इत्युच्यते। सानुबन्धकस्य इदं ग्रहणं वर्तते। तदा उच्यते एवं तर्हि तदनुबन्धकस्य ग्रहणे अतदनुबन्धकस्य ग्रहणं न इत्येवं पितः न प्राप्नोति। तदनुबन्धग्रहणे यः अनुबन्धः तत्र स्वीकृतः वर्तते तद्भिन्नस्य अनुबन्धस्य अवस्था अनुबन्धस्य सत्त्वे तत्र ग्रहणं न स्यात्। तेन इत्येवं पितः न प्राप्नोति। एतदर्थम् अत्र पितः ग्रहणं करणीयम् इति आयाति। अत्र कैयटः किञ्चित् एतद् विषये स्वीयं विचारं प्रस्तौति। कथयति सूत्रन्यास प्रदर्शन परम इदम्, अर्थात् सूत्रन्यास एवं रूपं करणीयं, रूपः करणीयः। अत्यन्त विषयं तु वचनम्। अत्वन्त विषय, अतु विषय, अत्वन्त विषय, न तु असन्त विषय वचनं वर्तते। अनवबन्ध ग्रहणम् इत्यस्य किं तात्पर्यं वर्तते? तस्य विषये कैयटः कथयति उकारस्य अनुबन्धस्य सूत्रोपात्तत्वात् अतु इति उच्यते। अतु अतु इत्यत्र उकारानुबन्धः तत्र गृहीतः वर्तते। तो उकारानुबन्धस्य सूत्रोपात्तत्वात् तद् व्यतिरिक्तानुबन्ध अभावेन तस्य अननुबन्धकत्वं भवति। यथा अत् इति किञ्चित् स्वरूपं वर्तते, उकारानुबन्धः नास्ति, तर्हि अननुबन्धकत्वं तस्य भवति इति तात्पर्यम्। उकारानुबन्धस्य उकारस्य अनुबन्धसूत्रोपात्तत्वात् तद् व्यतिरिक्तानुबन्धाभावेन अननुबन्धकत्वं तस्य ज्ञातव्यं वर्तते। भाष्यकारः अत्र किं कथयति? अनुबन्धमात्राभावे अननुबन्ध व्यपदेशः युक्तः। व्यपदेशानां व्यवहारः, विशिष्टः अपदेशः व्यवहारः इति व्यपदेशः, विशिष्ट व्यवहारः इत्यर्थः। अनुबन्धमात्राभावे अनुबन्धक व्यपदेशः। अननुबन्धकं न अनुबन्धरहितः, अविद्यमानः अनुबन्धः यस्मिन् असौ अननुबन्धः। इह च अनुबन्धः उकारः अस्ति इति मत्वा अननुबन्धकस्य ग्रहणम् इत्युच्यते। अत्र भिन्ना कश्चन अन्या परिभाषा अपि दर्शिता भगवता भाष्यकारेण। तदनुबन्धकस्य ग्रहणे अतदनुबन्धकस्य ग्रहणं न इत्येवम्। किं तात्पर्यम् एतस्याः परिभाषायाः? यः च एकः अनुबन्धः गृहीतः वर्तते। कस्य सः अनुबन्धः? उकारः। अतु इति उकारानुबन्धः वर्तते। ये च अनुबन्धः उकारः अस्ति इति मत्वा अननुबन्धकस्य ग्रहणे इत्युच्यते। परिभाषा स्वरूपं तत्र अन्या परिभाषा अत्र कृता वर्तते। तदनुबन्धकस्य, तदनुबन्धकस्य किं तात्पर्यं? सः एव अनुबन्धः यस्य, असौ तदनुबन्धः, सः उकारः अनुबन्धः यस्य दर्शितः वर्तते, स एव तस्य अनुबन्धः इति तदनुबन्धकः इति भवति। अर्थात् उकारानुबन्धकस्य ग्रहणे उकारानुबन्धकरहितस्य ग्रहणं न भवति इत्यर्थः। स च अन्यः अनुबन्धः यस्य स अतदनुबन्धकः। यद्येवं वक्तवतोरपि
ककारानुबंधक सद्भावात् ग्रहणं न प्राप्नोति यतो हि तद व्यतिरिक्त उकारानुबंध व्यतिरिक्तस्य ककारानुबंधस्य तत्र सत्त्वात् तवतोरपि तवतो तो अत्र द्विवचनद्वयं तत्र द्विवचनं कथितं वर्तते अर्थात् डवत् इत्यस्यापि तवत् इत्यस्य उभयोरपि ग्रहणं न स्यात् कथम् एकत्र डकारानुबन्धः अपरत्र ककारानुबन्धः तर्हि कथमत्र ग्रहणं स्यात् तदा उच्यते यद्येवम् उक्तवतोरपि ककारानुबन्धसद्भावात् ग्रहणं न प्राप्नोति उच्यते आनन्तर्य लक्षणे अनुबन्धानुबन्धवतो संबंधे तवतु शब्दस्य ककारानुबन्धः न तु अतु शब्दस्य उच्यते आनन्तर्य लक्षणे अनुबन्धानुबन्धवतोः संबंधे अनंतर लक्षण इत्युक्ते अनंत लक्षण इत्यस्य किं तात्पर्यं भवति अत्र कैयटः कथयति अनंतरे लक्षणे अनुबन्धानुबन्धवतोः संबंधे तवतु शब्दस्य ककारानुबन्धः न तु अतु शब्दस्य अनंतर लक्षण इत्यस्य तात्पर्यं भवति अनुबन्धानाम् एकान्तत्व पक्षे अनुबन्धानुबन्धवतोः संबन्धः अनन्तर्यादेव ज्ञायते यत्र अनुबन्धाः अनेकान्तः इति पक्षः अनवयवः इत्यर्थः इति पक्षे यत्र अनन्तरलक्षणः लक्षणे अनुबन्धानुबन्धवतो संबन्धे तवत् शब्दस्य ककारानुबन्धः न तु अतु शब्दस्य किन्तु भिन्नदशायां यदा उच्यते तदा किं स्यात् तद्विषये न किमपि कथयित्वा कैयटः कथयति यत् यमतुपि तु पकारः अतु शब्दस्य अनन्तरः अत्र अतु शब्दस्य अनन्तरः पकारानुबन्धः वर्तते तेन असौ अनुबन्धवान् भवति अतु इति अर्थात् ककारानुबन्धः डकारानुबन्धः मतुपिति समुदाय तवत् इति समुदायस्य डवत् इति समुदायस्य भवति किन्तु पकारानुबन्धः अतु इति भवति अतु इत्यस्य भवति अत्र मतुपित्यत्र तेन पकारानुबन्धः अत्र अतु शब्दस्य अतः असौ अनुबन्धवान् अतु इति भवति अतः स अनुबन्धकस्य ग्रहणं न भवति इति तात्पर्यम् तेन मतुपः ग्रहणं न भवितुमर्हेत् एतदर्थं पिता उपसंख्यानं कर्तव्यम् इति वार्तिककारः ब्रवीति इति कथनस्य समर्थितत्वात् अत्र भाष्यकारः कथयति भवतु नाम तर्हि अत्वसन्तस्य पितः च धातोः इति सूत्रस्वरूपं वा भवेत् नाम तर्हि संख्यानं कर्तव्यम् उच्यते न कर्तव्यम् कथं भवान् कथयति पूर्वं कथयति कर्तव्यम् अनन्तरं कथयति न कर्तव्यम् किम् एतस्य विषये भवतः तर्कः वर्तते उच्यते तावत् तत्र सर्वत्र शास्त्रे अनुबंध विनिर्मुक्तस्यैव प्रत्ययस्य आगमस्य आदेशस्य वा उपस्थितिर्भवति अत्रापि मतुपित्यत्र पकारः अनुबन्धः भवति तस्य लोपे सत्यैव मत इति भागस्य उपस्थितिर्जायते अतएव भाष्यकारः कथयति पकार लोपे कृते न अतुबन्तं भवति पकार लोपे कृते सह अतुबन्तं न भवति अत्वन्तमेव भवति अतु एव अवशिष्यते न तु अतुबो इति अवशिष्यते यथैवं तर्हि पकार लोपे कृते न अतुबन्तं एव उकार लोपे कृतेपि न अत्वन्तं तर्हि अत्वन्तमेव स्यात् उकार लोपे कृते सति यथा पकार लोपे कृते सति अतुबन्तत्वं न तस्य सिद्ध्यति तथैव उकार लोपे कृते अत्वन्तमपि न सिद्ध्येत इति प्रश्नः जायते एव
तदा उच्यते ननु च भूतपूर्वगत्या भविष्यति अत्वन्तं भूतपूर्वगतिमादाय यतो हि पूर्वं मतुपीति यत् स्वरूपं वर्तते तत्र अत्वन्तम् अतु इति रूपम् आसीत् उकारलोपात् प्राक् तर्हि अत्वन्तं भवति भूतपूर्वगत्या तथा भविष्यति यदा यथैव तर्हि भूतपूर्वगत्या अत्वन्तम् एवं तत्र अतुवन्तत्वमपि तस्य सिद्ध्येत तर्हि किं करणीयम् एतद् विषये भाष्यकारः कथयति एवं तर्हि आश्रियते भूतपूर्वगतिः अत्वन्तं नाश्रियते क्षमताम् आश्रिय एवं तर्हि आश्रियमाणे भूतपूर्वगतिः आश्रियमाणे तो भूतपूर्वगतिः क्रियते अत्वन्तं चाश्रियते न अतुवन्तम् आश्रियते अतु इति स्वरूपमेव आश्रियते इत्यर्थः अत्र पकार लोपे कृते न अतुवन्तं भवति इति यत् कैयटनस्य भाष्यकारस्य कथनं वर्तते तत्र कैयटः कथयति अयम् अत्र अर्थः पकारः अनुबन्धः प्रत्ययस्य न तु तदेक एकदेशस्य ततश्च प्रत्ययैकदेशग्रहणात् अव्यापारे पूर्वोक्तयोः परिभाषयोः प्रत्ययैकदेशग्रहणात् अत्र अव्यापारः पूर्वोक्त परिभाषयो नाम अत्र अननुबन्धग्रहणे सानुबन्धकस्य ग्रहणम् अथवा तदनुबन्धग्रहणे अतदनुबन्धकस्य ग्रहणं न ग्रहणं न अत्यनयोः परिभाषयोः अत्र प्राप्तिर्न स्यात् श्रूयमाणस्य वर्णो रूपं भिन्द्यात् यः वर्णः श्रूयमाणः भवति स एव भेदकः भवति रूपं भिन्द्यात् न च पकारः श्रूयते इतरः श्रूयमाणस्य भेदकत्वे उकारोऽपि लोपात् न भेदकः स्यात् इति प्रश्नः जायते अतएव यथैव तर्हि पकारलोपे कृते नातुबन्तत्वम् एवं उकारलोपे कृते नात्वन्तं स्यात् इति प्रश्नः जागरति तदा अत्र उच्यते अत्र इतरो भेदकत्वेन आश्रियमाणे भूतपूर्वगतिर्युक्ता नान्यत्र अर्थात आश्रियमाणे भूतपूर्वगति भवति तो अत्वन्तं चाश्रियते अत्वन्तं अतुबन्तत्वं नाङ्गीक्रियते अर्थात पकारानुबन्धः भिन्नः उकारानुबन्धः भिन्नः इति मत्वा अत्र अतु इति स्वरूपं सुरक्षितं भवति इति भगवतः भाष्यकारस्य कथनम् एतद्विषये अत्र भाष्यकारः पुनः एतद् व्याख्याति न सिद्ध्यति कथं न सिद्ध्येत एहि व्याकरणे सर्वेष्वेव सानुबन्धक ग्रहणेषु रूपम् आश्रियते अस्य अत्र अस्य एतद् रूपमिति इह व्याकरणशास्त्रे एतस्मिन् व्याकरणशास्त्रे सर्वेष्वेव सानुबन्धक ग्रहणे यत्र तनुबन्धकस्य ग्रहणं भवति रूपम् आश्रियते रूपम् आश्रियते नाम सानुबन्धकस्य स्वरूपस्य ग्रहणं तत्र क्रियते अत्र अस्य एतद् रूपम् रूप निर्ग्रहणं शब्दस्य नान्तरेण लौकिकं प्रयोगम् अर्थात लौकिकं प्रयोगं विनैव अत्र प्रत्ययस्य आदेशस्य आगमस्य च रूप निर्ग्रहणं भवति शब्दरूपेण तस्मिंश्च लौकिके प्रयोगे सानुबन्धकानां प्रयोगः नास्ति लौकिके प्रयोगे सानुबन्धकानां प्रयोगः न भवति इति कृत्वा द्वितीयः प्रयोगः उपास्यते अर्थात् अनुबन्धविनिर्मुक्तः तत्र प्रयोगः अत्र उपास्यते तस्य क्रियते इत्यर्थः तस्य ग्रहणं क्रियते कोऽसौ उपदेशः उपदेशत्वम् उपदेशे यत् स्वरूपं वर्तते प्रत्यादेशागमानां तदेव स्वरूपं तस्य क्रियते उपदेशे चैतत् अतुबन्तं नात्वन्तं
अतु इति स्वरूपं वर्तते, अतु इति स्वरूपं नास्ति। अतः यतोहि यः पक्षः वर्तते अनुबन्धः एकान्तः, एकान्तानुबन्धपक्षे उपदेशे तत्र सानुबन्धकस्य सर्वस्य स्वरूपस्य तत्र ग्रहणं क्रियते, तस्य तथैव स्वरूपं गृह्यते अपि दृश्यते अपि। तो पकारे सति अत्वं तत्त्वं तत्र न सिद्ध्यति। द्यतुप् डतुप् इत्यत्रापि एकदेशं यतम् आश्रित्य यतोश्चातदर्थे इतर ड्यड्यौ वामदेवाड्यड्यौ एकत्र ड्यत् प्रत्यय करते ड्यौ प्रत्यय अवशिष्यते तत्र डकार लोपे कृते अत्र यत यौ इति सिद्ध्यति। तो यतम् आश्रित्य यतोश्चातदर्थे इत्यत्र ग्रहणे प्राप्ते तदनुबन्ध परिभाषाया निवृत्ति अत्र क्रियते। अत्र विषय भाष्यकारः कथयति यदि पुनः अच्छब्दं गृहीत्वा दीर्घत्वम् उच्येत नैवं शक्यम्, इहापि प्रसज्येत् जगत् जनगत् केवलम् अत् इति स्वरूपं मत्वा अत्र उच्यते दीर्घ कार्यम्। यदा यद्युच्यते अर्थविवरण्य अनर्थकस्य येनेन समाधानं स्यात् अनया परिभाषया तदा तदपि न, इत्येवम् एतस्य न भविष्यति। यहापि तर्हि प्राप्नोति कृतवान् भुक्तवान् अत्रापि प्राप्नोति। को तर्हि स्यात् पचन यजन अत्रापि दीर्घ स्यात्, अत्र तु नेष्यते। अनिष्टं च प्राप्नोति इष्टं च न सिद्ध्यति, तस्मात् उपसंख्यानं कर्तव्यम्। तस्मात् उपसंख्यानं कर्तव्यम्। किं कस्य उपसंख्यानं करणं? पितः उपसंख्यानं कर्तव्यं, पितः एव ग्रहणं भवति। तो पित् यत् अत्वन्तं वर्तते तस्य ग्रहणं भवति। तेन डवत् इत्यस्य एवं कृतवत् इत्यस्य अत्र अतुग्रहणं न स्यात् इति अनया रीत्या एतस्य विचारः आयाति। इत्थम् अत्र विचारः सञ्जातः। अग्रे तावत् सूत्रं वर्तते अज्जनगमां सनि। अत्र अज्जनगमां सनि इति विषये अत्र काशिकाकारः वदति यत् अजन्तानाम् अंगानां हानिगम्योश्च सनिजलादौ च परे दीर्घः भवति। यह अजंत शब्दः, अजन्तः यह अंगः भवति। अंग अजन्तं यदंगम्। अथ च हन धातुः गम धातुः अनयोः झलादौ सनि परे किं भवति? तत्र अजन्तस्य अंगस्य यः अन्त्यः हन धातोः गम धातुः यः अच् तस्य दीर्घः भवति सनि परे। अजन्त धातोः अत्र विग्रहः अत्र कृतः वर्तते वी धातुः एवं स्तु धातुः। तो वेति वेतुम इच्छति इति विवेशति, स्तोतुम इच्छति इति तुष्टुषति। स्तुनि धातु वी धातु स्तुनि धातु अत्र सन प्रत्ययः। अत्र सन्नन्तस्य धातु संज्ञायां जातायां पूर्वं सनि कृते अत्र द्वित्वं सन्निगो इति द्वित्वं भवति, अभ्यासादिकार्यं भवति, विविश इति भवति, तुस इति भवति। अत्र झलादौ सनि परे अत्र वि घटकस्य इकारस्य स्तु घटकस्य उकारस्य अत्र दीर्घः भवति। अनेन सूत्रेण विवीश तुष्टुष
इति भवति। अनन्तरं लट् इति विसर्ग कृते विवेशति तुष्टुषति। एवं क्री धातोः सन् प्रत्ययः कर्तुम् इच्छति चिकीर्षति। अत्रापि क्री धातोः अत्र सन् प्रत्यय कृते सति। अत्र गुणे क्षम्यताम्, अत्र इत्वे रफरे किर स इति भवति। अत्र द्वित्वादिकारे किर किर चिकिर की घटकस्य रेफ अत्र द्वित्वे चिकीर्ष इति जायते। एवं जिहीर्षति अत्र ह्रीहरण्य धातु हर्तुम् इच्छति जिहीर्षति अत्रापि दीर्घ भवति। हन धातु हन्तुम् इच्छति जिघांसति अत्र भवति। अत्र अकार हन घटकस्य अकारस्य दीर्घे सति जिघांसति एवं अधिजिगांसते इत्यत्रापि दीर्घ भवति। अत्र गमेः इङादेशस्यैव इति वक्तव्यम्। अर्थात यदा गमेः अत्र यदा इङ इति आदेशः भवति तर्हि तस्य तद्घटकस्य इकारस्यैव अत्र दीर्घः भवति इति वक्तव्यम्। कश्चन कथते गमे ऋङादेशस्य वक्तव्यम् इह मा भूत् संजिगंसते वत्सो यमात्रेति। अत्र इण इक इंग अर्थात इंगादेशस्य तात्पर्यं भवति अत्र इंग अध्ययने धातोः यदा अत्र गम इति आदेशः भवति तस्यैव गमः अत्र दीर्घः भवति अन्यस्य न भवति इत्यर्थः। गमे ऋङादेशस्य ऋङादेशः यः गम धातुः तस्य उपधाभूतस्य दीर्घः भवति एवं कथयति अत्र। या तस्य अचः दीर्घः भवति अत्र उपधाग्रहणं तु नास्ति तस्य अचः दीर्घः भवति इति वक्तुं शक्यते। एवं यतो हि इण धातोः इक धातोः इंग धातोः एतेषां स्थाने गम इति आदेशः भवति। तो अत्र इंगादेशस्य गमः ग्रहणं भवति स्वतन्त्रस्य गम तत्र गम द्विगमने धातोः अथवा इगादेशस्य अथवा इडादेशस्य ग्रहणं भवति। अतः एकं धातुं वर्जयित्वा त्रयाणाम् आदेशस्य ग्रहणं तथा च वक्ष्यति अजादेशस्य गमे। एवं च इण इको आदेशस्यापि गमेर् भावकर्मणो आत्मनेपदे इड भावे झलादौ सनि अजन्म इति दीर्घः भवति तेन संजिज्ञास्यते संजिगंसते। अत्र समो गमृच्छि इत्यत्र आत्मनेपदं विहितम् अत्र वर्तते। तेन एवं इह माभू संजिगंसते वत्सो मात्रेति। स्वर्गम लोकम समिजिगांसत इति छन्दसि यद अनिगादेशस्यापि दीर्घत्वं दृश्यते तत् अन्येषां दृश्यते इत्यनेन दीर्घः इति कथनस्य कथयति काशिकाकारः। अथवा इहाज ग्रहणं न कर्तव्यम् शनि दीर्घः भवति तादेव सूत्रं कर्तव्यम् अच ग्रहणं न करणीयम् इत्यर्थः। तत्र अचा गृह्यमाणस्य विशेषणे सति अत्र सिद्धम अजन्तस्य दीर्घत्वं तत्क्रियते प्रवृत्ति भेदेन गमेर विशेषणार्थं स्यात् अजन्तस्य अंगस्य दीर्घः भवति अजादेशस्य गमे इति आदेशो ततो अत्र गमे ऋङादेशस्य वक्तव्यम् इति न कर्तव्यं भवति। तात्पर्यम् इदं वर्तते अत्र अज्जन गमां सन इत्यत्र हन धातोः गम धातोः अचः दीर्घः भवति अजादेशस्य गमः अपि ग्रहणं भवति तेन सर्वस्य अजादेशस्य गमः ग्रहणम् अत्र कर्तुं शक्यते। फलतः अत्र गमे ऋङादेशस्य इति वक्तुम् इति वार्तिकस्य आवश्यकता न भवति इति भाष्य रीत्या अत्र प्रतिपादितवान् काशिकाकारः। पश्यामस्तावत् वयम् एतस्मिन् विषये भाष्यग्रन्थम्। भाष्यकारः कथयति पूर्वं तथैव प्रश्नम् उत्थापयति गमेर् दीर्घत्वे इङ्ग्रहणं गमेर् दीर्घत्वे इङ्ग्रहणं कर्तव्यम्
इंगः गमे ही इति वक्तव्यः अर्थात गमादेशस्यैव इंगादेशस्यैव गमग्रहणं कर्तव्यम् तेन अन्यत्र न भवेत् यत्र इकः अत्र गमादेशः तस्य ग्रहणं न भवति संजिगंसते इति अत्र न स्यात् दीर्घः अन्यथा संजिगांसते इत्यत्रापि स्यात् अत्र कैयटः कथयति एतद्विषये इह बहवो गमयः गन्धृगतौ इति धातुः णौ गमिरबोधने इति धातुः सनिच इति इणादेशस्य गमिः इणोदिकः इति इत्यत्रापि वक्तव्यम् इति इकादेशः इंगश्च इंगादेशस्यापि गमः ग्रहणम् अत्र एवं रूपेण चत्वारः गम धातवः भवन्ति एकः अनादेश रूपः अपरे त्रयः तावत् गमादेश रूपः वर्तन्ते यत्र गमादेशः भवति तत्तेषां तथा ग्रहणं वर्तते तत्र इणः इकः इंगः गमिः एकः एव आदेशः उपलक्ष्यते इंग इत्यनेन अर्थात् अत्र यद्यपि केवलं गमेर दीर्घत्वे इंग्रहणं कृतम् अत्र वर्तते किन्तु अत्र कैयटः कथयति अत्र इंग्रहणम् अन्येषामपि उपलक्षकं भवति स्वबोधकत्वे सति सूत्रबोधकत्वम् इंगादेशबद्धकत्वे सति तत्र आदेशरूप गमः अत्र ग्रहणं सर्वथा भवति तात्पर्यं किम् यथा अत्र इंगः गम आदेशः तथैव अत्र इकः गमादेशः इणः गमादेशः तर्हि समेषाम् इगादेश गमां धातूनां ग्रहणं भवति तेन समेषाम् अर्थात् आदेशरूपाणां धातूनां ग्रहणं भवति तेन इगादेशस्य इणादेशस्य इंगादेशस्य त्रयाणपि अत्र गमाम् अत्र ग्रहणं भवति इति कैयटः प्रतिपादयति तेन अचस्थाने यौ हनिगमी एवं ईणिगादेशस्यापि गमे आत्मनेपदे इडभावे दीर्घत्वेन भाव्यम् इति प्रतिपादितवान् कैयटः अग्रे तावत् पुनः विचारः प्रवर्तते वार्तिकमस्ति अग्रहणे हि अनादेशस्यापि दीर्घप्रसंगः चेत् अत्र इंगादेशस्य ग्रहणं भवति इति नोच्यते तर्हि अग्रहणे अनादेशस्यापि अर्थात् गम दीर्घतो धातोः यः गम धातुः वर्तते तस्यापि दीर्घप्रसंगः स्यात् क्रियमाणे हि इंग्रहणे अनादेशस्यापि दीर्घत्वं स्यात् तेन अधिजिगंसते वत्सो मात्रेति अत्रापि प्राप्नुयात् तदा उच्यते अयं दोषः तु न भवितुमर्हति कथमिति नवाच्छन्दस्यनादेशस्यापि दीर्घत्वदर्शनात् ततः एवं न उच्यते अनादेशस्यापि दीर्घत्वं दृश्यते छन्दसि नवा इंग्रहणं कर्तव्यं किं कारणेन छन्दसि अनादेशस्यापि दीर्घत्वदर्शनात् छन्दस्य अनादेशस्यापि गुमेर् दीर्घत्वं दृश्यते स्वर्गं लोकं जिगांसत एवं रूपेण संजिगांसत इति प्रयोगः जायते अत्र संजिगांसत इति प्रयोगः लेट् लकारस्य वर्तते इति ध्यातव्यं वर्तते यथा केचन कथयन्ति सर्वत्र लेट् लकारस्य रूपं न प्राप्नोति तैः अत्र एतत् छन्दसः वाक्यम् अत्र द्रष्टव्यं भवति संजिगांसत लेटो डाटो इत्यनेन अडागमः अत्र विहितः वर्तते इतश्च प्रश्नेपदोक्तिनिकारस्य लोपः जायते तेन अद्य संजिगांसति इति वर्तते छन्दसि अनादेशस्यापि गमेर् दीर्घत्वदर्शनात् अत्र इंग्रहणम् अनर्थकम् अतः इंग्रहणं न कर्तव्यम् तदा पुनः एतत् विषये उच्यते यथैव तर्हि छन्दसि अनादेशस्य गमेर् दीर्घत्वं भवति एवं भाषायामपि प्राप्नोति तर्भाषायां न स्यात् तदर्थम् अत्र ग्रहणं करणीयं भवति भाष्यकारः कथयति भवता कथनम् उचितमस्ति
किंतु अत्र तथा कर्तव्यं नास्ति। कथमिति योग विभागः करिष्यते। अत्र योग विभाग क्रियते। कथं भूतः योग विभागः? अचः सनि इति प्रथमः योगः। अजन्तानां सनि दीर्घः भवति। अनन्तरं हनिगम्योः, हनिगम्यो इत्यत्रापि सनि इत्यस्य अनुवृत्तिर्भवति, अचः इत्यस्यापि अनुवृत्तिर्भवति। तेन हनिगम्योः अचः दीर्घः भवति सनि। तत्र एवं क्रियते। हनिगम्योः सनि दीर्घः भवति अच इत्येव। अचः स्थाने एव हनिगमी, तत्र अचः स्थाने यो हनिगमी तस्यैव दीर्घः भवति। तो अचः सनि इत्येको योगः तत्र दीर्घश्रुत्या अचि परिभाषोपस्थान अजन्तस्य दीर्घे सिद्धे अधिग्रहण उत्तरार्थं विज्ञास्यते। तेन अत्र सभासति अथ उपदाग्रहणम् अनुवर्तते उताहोरा इति प्रश्नः जागर्ति अत्र। यतो हि हनिगम्यो तत्र तु अजन्तत्वं नास्ति, हलन्तत्वं वर्तते। तर्हि कथम् अत्र दीर्घः स्यात्? तथा उपदाग्रहणं तु करणीयं वा न वा करणीयम्? किञ्च अतः अत्र कथम् एवं भूतः विचारः समागतः इति प्रश्नः। तद्विषये उच्यते सनि दीर्घे उपधाधिकारश्चेत् व्यञ्जन प्रतिषेधः। सनि दीर्घे, सनि परे दीर्घ विधान विषये तत्र उपधाधिकारश्चेत्, यदि चेत् उपधाधिकारः तर्हि व्यञ्जनस्य प्रतिषेधः वक्तव्यः। व्यञ्जनस्य न भवति, स्वयमेव तत्र स्यात्। चिचीषति, तुष्टुषति, अत्र एवं रूपेण तत्र भवति। एवं तर्हि अत्र किं करणीयं? निवृत्तम्, अर्थात् उपधाग्रहणस्य निवृत्तिः क्रियते। अनधिकारे उक्तं किमुक्तं? हनिगम्योः दीर्घेषु अधिग्रहणं भवति। यथा हन इत्यस्य दीर्घः, गम इत्यस्य दीर्घः, तर्हि अधिग्रहणं करणीयं भवति। अर्थात् येषाम् अनयोः धातोः यः अच् तस्य दीर्घः भवति, तदा दीर्घः तत्र दोषः न भवति। उच्यते अत्र विषये अनधिकारे हनिगम्यो दीर्घेषु अधिग्रहणं करणीयम्। उच्यते न अत्र दोषः नास्ति। कथं दोषः न भवति? अत्र विषये उक्तमेतत् ह्रस्वो दीर्घः पुलतः इति यत्र ब्रूयात् अचः इत्येतत् तत्र उपस्थितं भवति। अर्थात् यस्य ह्रस्वस्य विधानं, यत्र दीर्घस्य विधानं, यत्र प्लुतः विधानं, तत्र अचः इति षष्ठ्यन्तं पदम् उपतिष्ठते। अचः इति परिभाषासूत्रं वर्तते। ह्रस्व दीर्घ प्लुत शब्दैः यत्र अज् विधीयते, यत्र ह्रस्व दीर्घ प्लुतः विधीयन्ते तत्र अचः इति षष्ठ्यन्तं पदम् उपतिष्ठते। अतः अचः स्वयमेव अत्र उपस्थितः भविष्यति। अचः दीर्घः स्यात्। अत्र न तु उपधाग्रहणं करणीयं न किमपि ग्रहणं करणीयं। तेव रूपेण एतस्य सूत्रस्य विचारः भगवता भाष्यकारेण सम्यक् विहितः। अनन्तरं सूत्रं वर्तते छवोः षूडनुनासिके च। एतद्विषयेपि अस्माभिः ज्ञातव्यं वर्तते। पूर्वमत्र काशिकाकारः एतद्विषये किं वक्ति तावत् पूर्वं विचार्यते। अनन्तरम् एतद्विषये भाष्यदृष्ट्या वयं विचारं कुर्मः। अत्र काशिकाकारः कथयति छवोः, छ इत्येतस्य सतुक्कस्य, यत्र अर्थात् तुक् विशिष्टः छकारः यत्र कथितः वर्तते, छ इति अर्थात् तकारयुक्तः, एवं वकारः, तस्य स्थाने अत्र क्रमशः श इति ऊठ इति एतौ आदेशो भवतः। अर्थात् तुग विशिष्टस्य छकारस्य स्थाने अत्र श इति आदेशः भवति, एवं वकारस्य स्थाने ऊठ इति आदेशः भवति। कदा भवति? अनुनासिकादौ प्रत्यये परतः। अनुनासिकादि प्रत्यय परे क्वौ झलादौ च किंगिति। अर्थात क्वौ इत्युक्ते की परे अर्थात क्युप
क्विन झलादौ क्युप् किन् इति परे च किङिति यथा प्रश्नः विष्णः प्रश्नः विष्णः अत्र प्रश्धातुः विषधातुः अत्र नङ् प्रत्ययः अत्र प्रश्नः विष्णः इति कथं भवति तत्र प्रश्धातुः विषधातुः नास्ति अभी तो प्रच्छधातुः विच्छधातुः वर्तते अत्र नङ् प्रत्ययः भवति जय श्री राम। तेन किं भवति अत्र विच्छ प्रच्छ इत्यत्र यः छकारः वर्तते सः छकारः तुगागम विशिष्टः कथमिति छेच इति सूत्रेण तत्र तुग् सर्वदा प्रच्छ विच्छ इति धातु स्वरूपम् छेच इति तुकि कृते सति अनुबन्धलोपे शुत्वे कृते विच्छ प्रच्छ इति भवति तस्मात् नङ् प्रत्ययः नङ् इति किङित् वर्तते ङित् वर्तते तस्मिन् परे अत्र छो षूडनासिक इति सूत्रेण छकार स्थाने षकार इति आदेशः वर्तते तेन प्रश्न विष्ण इति भवति वकारस्य ऊठ् यथा स्योनः इति वर्तते अत्र शिव धातुः वर्तते शिव धातुः अत्र नङ् प्रत्ययः भवति अत्र किं वर्तते शिव इत्यत्र वकारः वर्तते तस्य स्थाने ऊठ् इति आदेशः भवति तेन सि उ न इति जायते अत्र न प्रत्यय परे पुंगलघुदस्य गुणे कृते सि ओन् इति भवति यणि सति स्योन् इति जायते अतएव अत्र उच्यते अत्र नङ् प्रत्ययः नास्ति क्षम्यताम् अत्र न प्रत्ययः एव वर्तते औणादिकः न प्रत्ययः शिवधातोः औणादिके न प्रत्यय लघुगुणात् पूर्वम् ऊठ् क्रियते लघुगुणस्य प्राप्तिर्भवति तद्गुणं प्रबाद्य पूर्वम् ऊठ् अत्र जायते अनेन सूत्रेण ऊठि सति अत्र पुनः गुणे अन्तरङ्गत्वात् कृते यणादेशे यणादेशः भवति अन्तरङ्गत्वात् यणादेशे नानाश्रयत्वाच्च न वारणादङ्गबली इत्यस्य प्रवृत्तिरत्र न भवति नानाश्रयत्वात् एवम् एतत् उदाहरणद्वयं वर्तते क्वौ छस्य शब्द अत्र क्वौ छस्य क्विप् प्रत्यय परे अत्र षकार आदेशः भवति यदा शब्दं पृच्छति शब्द प्राट् तो शब्दं पृच्छति शब्द प्रच्छ इति भवति अत्र क्विप् प्रत्ययः क्विप् च इति सूत्रं वर्तते कर्मणि उपपदवरे धातोः क्विप् प्रत्ययः भवति अत्र छ इत्यस्थाने छोषुदन्ति सूत्रेण ष इति आदेशः वर्तते शब्द प्रश् इति भवति अत्र दीर्घे सति शब्द प्राश इति जायते ब्रश ब्रश शांश इति सूत्रेण अत्र शकारस्थाने मूर्धन्यषकारः अनन्तरं जस्त्वे चर्ते कृते शब्द प्राट् इति रूपत्वेन क्विब्वच इत्यादि औणादिकः क्विप् दीर्घश्च इति अत्र कथयति कौप् एवं गोविट् गां विच्छति इति गोविट् अत्रापि छ इत्यस्थाने ष इति अत्रापि क्विप् प्रत्ययः अक्षम अक्षय दीर्घः इति अक्षद्युः अत्र ऊठागमः भवति वकारस्य क्विप् परे हिरण्यं स्ठीवति इति हिरण्यष्ठ्युः असिद्धं बहिरंगमं तरंगे इति नाजन्तरे इति प्रसिद्धते अत्र अंतरंगत्वात् अत्र अन्यत् कार्यं नैव जायते इत्यर्थः झलादौ छस्य झलादु प्रत्यय परे झलादु किन्गित् प्रत्यय परे यतो हि अत्र एवम् अस्ति अत्र यत् सूत्रस्य स्वरूपं वर्तते छत्तुकस्य
छस्य वकारस्य च स्थाने क्रमशः श इति ऊठिते आदेशो भवतः तत्र प्रथमः पक्षः अनुनासिकादौ प्रत्यय परे, द्वितीयः पक्षः झलादौ कौ परे, नहीं कौ परे, तृतीयः पक्षः झलादौ कितिकित् प्रत्यय परे। तत्र प्रथमस्य उदाहरणं वर्तते अनुनासिके परे, अनुनासिकादौ प्रत्यय परे। तस्य उदाहरणद्वयं प्रश्नः विष्णः। एवं स्योन अत्र अनुनासिकात् प्रत्ययः न इति वर्तते। अनन्तरं क्वौ परे, एतस्य उदाहरणं भवति शब्दप्राट् गोविट् अक्षद्युः हिरण्यष्ठ्युः। झलादौ कितिकित् प्रत्यय पृष्ठः, अत्र कित् प्रत्ययः पृष्ठः, पृच्छ धातु अत्र ट प्रत्ययः पृष्ठः भवति, अक्तवतु प्रत्ययः पृष्ठवानि भवति, पृष्ट्वा त्वा प्रत्ययः, अत्र त्वा प्रत्ययः अपि झलादि वर्तते प्रत्ययः। एवं दिव धातु क्ता प्रत्ययः द्युतः इति वदति, द्यूतवान् द्यूत्वा किञ्चित्येव द्युभ्याम् अत्र न भवति, अत्र झलादौ वर्तते, झलादि प्रत्ययः द्युति वा द्युभ्यां वर्तते भ्याम् इति, किन्तु कितकित् नास्ति, अतः अत्र न प्रवर्तते। तेन अत्र किं भवति, दिव इति उत् अत्र जायते वर्तते, अतः अत्र न प्रवर्तते द्युभिः। केचिदत्र किङिति इति न अनुवर्तयन्ति, तर्हि द्युभ्यां द्युभिः कथं स्यात्, तो उच्यते ऊठीकृते, ऊठीकृते स्यात् इति प्रश्नः। तत्र दिव इति तपरत्वात् मात्रा कालः भविष्यति, अर्थात् एकमात्रिका एव तत्र स्यात्। छशां शः इत्यत्र छ ग्रहणं न कर्तव्यम्, अनेनैव हि सर्वत्र शकारः विधीयते इति एकः विचारः अपि आगतः। ऊठस्थित करणम् एते धत्युष् इति विशेषणार्थं, वा ऊठ इत्ययमपि ठिदेव इत्येवम् एतत् सूत्र विषये विचारः अत्र समागतः। अत्र भादृश्य यः विचारः वर्तते एतस्य सूत्र विषये, तस्य वयं श्वः एतद् विषये विचारं कुर्मः। अद्य अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।